ఇంతటి అపూర్వమైన కార్యక్రమాన్ని వేద పఠనంతో ప్రారంభించవలసిందిగా యాదాద్రి అర్చక బృందాన్ని కోరుతున్నాం వేద పఠనం यस्विनावधीतमस्तु मा विद्विषावहै ॐ शान्तिशान् दिशान्तिः ॐ अनुहवं परिहवं परिवादं परिक्षपम् दुःस्वप्नम् दुरुदितम् तद् द्विषद्योतिशाम्यहम् अनुहोदम् परिहोदगुञ्जगुनेर्यलशाम् मृगस्य श्रुतमक्ष्णया तद्विष ज्योतिशाम्यहम् आराते अग्निरस्त्वारात् परशुरस्तु ते निवादे त्वाभि वर्षद स्वस्ति दे स्तु वनस्पदे स्वस्ति मे स्तु वनस्पदे नमश्च कृष्णदे रुद्राय नमो रुद्राय श कृष्णदे गोष्ठमसि नमस्ते अस्तु मामाहि गुंशि शिगसि न शिवज्रो नमस्ते अस्तु मामाहि गुंसि उद्घातेव शकुने सामगायसि ब्रह्मपुत्र इव सवने शशुगुं शसी स्वस्ति नः शकुने अस्तु प्रतिनः सुमना भवा ममाग्ने वर्चा विहवेष्वस्तु वयन्ते धानाः सर्वम् बुषेमा मह्यम् नमन्ता ब्रलिशश्च दश्रयाध्यक्षेण पृतना जयेम मम देवा विहवे सन्तु सर्व इन्द्रावन्त मरुतो विष्णुरग्निः म भान्तरिक्ष मुर्गोपमस्तुमह्यं वादपवतम कामे अस्मिन्न मये देवा द्रविणमया जन्ता मय्या शिरस्तु मयि देवहूतीहै तनुवासुवीरा मह्यम यजन मम या निहव्याकूति सत्या मनसो मे अस्त ये नो मानिगा कदमच्छना विश्व देवासो अभिवोचता देवी षडर्वेदन कृणत विश्व इह वीरयध्वम् महास्महे प्रजया मातनो भिर मारधा मद्विशते सोमराजन अग्निर्मन्यं प्रदिनुदन पुरस्ता ददब्धो गोपा परिपाहिनस्त्वं प्रत्यंचो यंदु मैशाम चित्तं प्रभुधा विनेशतु धाता धातृणाम भुवन से यस्पतिर्देवगुम सभीता रमभिमाति इमै यज्ञमश्विनो भा बृहस्पतिर्देवाः पाद यजमानन्यर्धाद उरव्यचानो महिष शर्मयगम सदस्मिन् हवे पुरोहोतः पुरुक्षो

झमद्र मम तो हवामे जिजस्व नितिजस्विज्यम इमन्नो ये हमे जुष्स्वास्वु हरिवो मे दिनवा ओ भरंग सृणुया मेवा भद्रम् पश्ये माक्षभिर्यजत्राः स्थिरैरङ्गैस्तुष्टुवार्गम् सस्तनोभिः यशे मधेवहितम् यदायुः स्वस्ति न इन्द्रो वृद्धस्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नः सार्क्ष्यो अरिष्टरेमिः स्वस्ति न बृहस्पतिर्दधातु ॐ शान्ति शान्ति शान्तिः शण्णो वरुणः शण्णो भवत्परिहमा शण् इन्द्रो बृहस्पतिः शण् विष्णुद क्रमः नमो ब्रह्मणे नमस्ते वायो त्वमेव प्रत्यक्षम् ब्रह्मासि त्वमेव प्रत्यक्षम् ब्रह्म वदिष्यामि हृदम् वदिष्यामि सत्यम् वदिष्यामि तन्मामवतु तद्भक्तारमवतु अवतु माम भक्तारम ओम शांति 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 हरि ओम अंशत श्री लक्ष्मी नारसिंह स्वामी चरणारविंदार्पणमस्तु మరి కాసేపట్లో శ్రీ లక్ష్మీ నృసింహుని పరిణయోత్సవం జరుపుకోనున్న ఈ శుభ తరుణాన ఈ ప్రాంగణాన్ని వేదమంత్రాలతో ప్రతిభునింపచేసినటువంటి యాదగిరిగుట్ట అర్చక బృందానికి ధన్యవాదాలు తెలియచేసుకుంటున్నాం